आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। ओम श्रीगुरुभ्यो नमः। सभायै सभापतिभ्यश्च वेदेषु विज्ञानम् अहं वक्तुम् इच्छामि। विश्वाङ्मयेषु वेदाः सर्वतः प्रथमं परिगण्यन्ते। नितरां जानन्तीव समस्ता भारतवतंसा यद्विश्वेस्मिन् वेदानां स्थानं प्रप्रथमं वर्तते। तथा च सायणाचार्यैः स्वभास्य भूमिकायां कथ्यते यत् प्रत्यक्षेणानुमित्या वा यस्तु पायो न बुध्यते एनं विन्दन्ति वेदेन तस्माद् वेदस्य वेदता इति। वेदेषु विज्ञानं सम्बन्धिनं विषयाः बहवः सन्ति। भूतं भवद्भविष्यच्च सर्वं वेदात् प्रसिद्ध्यति मनुस्मृते मनुना कथनम् अस्ति यद् वेदेषु भूतं वर्तमानम् एवं भविष्यत् विषये वेदेषु प्रतिपादनं वर्तते। वेदेषु प्रथमं भौतिक विज्ञान विषये निरूपणं दृश्यते। तत्र भौतिक विज्ञाने अपि आदौ अग्निविद्या अस्ति। ऋग्वेदस्य प्रथम सूक्तम् अग्निदेवस्य कृते समर्पितम्। अनेनैव ज्ञायते यद् वैदिक काले एव अग्निदेवस्य महात्म्यं ज्ञातम् आसीत्। ऋग्वेदे प्रथम मंडले प्रथम मंत्रस्य अग्निवीणे पुरोहितं यज्ञस्य देवमृत्युजं होतारं रत्नधातमम्। अग्नि विश्वस्य प्रथमः आविष्कारः आसीत्। अस्य प्रयोगः भारतदेशे एव अभवत्। वेदेषु रसायनशास्त्रं द्वितीयं विज्ञानम् अस्ति। वेदेषु जलतत्त्वविमर्शः। वेदे रसायनविज्ञानेन सम्बन्धाः बहवः मन्त्रसमुपलभ्यन्ते। तत्र जलस्य उत्पत्तिः, जलस्य महत्त्वं, जलस्य भेदाः, जलात् सृष्टेरुत्पत्तिः, विविधा धातवः, धातूनां मिश्रणं, धातूनां विविधोपयोगः, जलानां रक्ताञ्च औषधिरूपेण प्रयुज्यते। अथर्ववेदस्य एकस्मिन् मन्त्रे जले अग्निः एवं सोमः भवतः। आपो भद्राकृतमृदापा आसन्नग्निः सोमौ बिभ्रत्यापयिताः। अत्र धातव्यत् यत्र ऑक्सीजन इत्यस्य कृते अग्निः मित्रः वैश्वानरः मातरिश्वा दयादि शब्दानां प्रयोगो विद्यते। अपां राजा वरुणः यासु अप्सु वर्तते इति सोमः यासु अप्सु वर्तते। यासु अप्सु स्थिताः विश्वे सर्वे देवाः ऊर्जम् अन्नं मदन्ति। वैश्वानरा अग्निः यासु प्रविष्टाः ताः अपः दैव्यः इह स्थं मामवन्तु। रसायनानां विषये ऋग्वेदस्य प्रथम मंडले सूत्रं निर्दिष्टमस्ति यत् मित्रवरुणयोः संयोगेन जलस्य प्राप्तिर्भवति इति ऋग्वेदम् उक्तम्। मित्रं हुवे पूतदक्षं च ऋषादशं घृतं धिया चीषाधन्ता। जलस्योत्पत्ति विषये अथर्ववेदं यत् जले अग्नि सोमौ भवतः अग्निशोमौ बिभ्रति आपः इत्ताः। वेदेषु जलस्य गुणः विमर्शः। जलस्य गुणानां विषये अथर्ववेदे प्रसंगो लभ्यते। अप्स्वासिन्मातरिस्वप्रविष्टाः प्रविष्टः देवाः सलिलान्यास्मन् बृहन्हातस्थो रजसो विमानः पवामानो हरितः आविवेश। वेदे एव जलस्य विविधाः भेदाः वर्णिताः। ते च यथा धन्वन्यजलम्, अनूप्यजलं, खनित्रजलं, वर्ष्यजलं, हैमवज्जलम्, उत्स्यजलं, सनिष्यजलं, सैन्ध्यवजलं, समुद्रीयजलम्। एकस्मिन् अथर्ववेदीय मंत्रे जलस्य पंचगुणाः उक्ताः। आपो यदवस्तपस्तेन तं प्रतीतपा। अथर्ववेदे मंत्रेः अथर्ववेदस्य पंचगुणाः उक्ताः। अथर्ववेदे शरीर विज्ञान दृष्ट्या एकस्मिन् स्थाने महत्वपूर्ण तथ्यमुक्तं वर्तते यत् शरीर अष्टविधानि जलानि शरीरं धारयन्ति यथा रस, रक्त, मांस, मेधा, अस्थि, मज्जा, वीर्य इमे शरीर जल रूपेण भवन्ति। अथर्ववेद उक्तं सन्ते मज्जामग्न्या भावतु शमूते परुषा परुः सन्ते मांसस्य विसर्स्तं समस्त्यपीरोहतु। वेदेषु विविध धातूनां विमर्शः। रसायन पदार्थस्य निर्माणे कथं संलिप्ताः भवन्ति इति वर्ण्यते।
अत्र लवणेन सुवर्णं संदध्यात् सुवर्णेन रजतं रजतेन लोहं लोहेन शीशं शीशेन लवणेन सुवर्णस्य सज्जीकरणं भवति सुवर्णेन रजतस्य रजतेन लोहस्य लोहेन शीशस्य उक्तं च छन्दोग्योपनिषदि लवणेन सुवर्णं संदध्यात् सुवर्णेन रजतेन त्रपुणा शीशं शीशेन लोहं लोहेन दारु चारुण चर्म वेदे रसायन तत्त्वं प्रदर्श्य अवादियास्केन महर्षि निरुक्तेः अथादित्यात् उदीची प्रथमा समावृत्य आदित्येकं संवा मणिं वा परिमृज्य प्रतिस्वरे यत्र शुष्कगोमयम् अस्पर्शयन् धारयति तत्पर्दीप्यते वेदेषु विविध देवाः जले सर्वे देवाः निवसन्ति इति ऋग्वेदस्य 10 मण्डले निर्दिष्टमस्ति यद्देवाः अददस्थलीरे संरब्धाः अतिष्ठत जलस्य उपयोगः केन करणीयः कथ्यते इति शुक्लयजुर्वेदस्य 9 अध्याये अपां रसम् उद्वशं सूर्ये समाहितम् अपां यस्यो रसन्तं वो गृह्णाम्यमुत्तमम् जलेन सूर्यस्य उत्पत्ति भवति इति ऋग्वेदे दृश्यते अत्र समुद्रा आगूढम् आ सूर्यम् अजर्भर्तना अष्टमहारसाः इति रसार्णवे ग्रन्थे माक्षिकं विमलं शैलं चपलं रसकस्तथा रसकोदरसश्चैव श्रोतो अञ्जनमथाष्टकम् अनेन व्याख्येन विदितं भवति यत् अथर्ववेदे रसायनविज्ञानस्य बहुत्रो मन्त्रोल्लेखः विद्यते जलस्य रसायनम् अन्येषामपि धातूनां रसायन समुल्लेखो वर्तते वेदेषु सर्वं निहितमस्ति उक्तं च वेदेषु विविधा विद्या वेदेषु विविधा कला वेदेषु ज्ञेयं विज्ञानं वेदेषु किं न विद्यते प्रणमामि।